नमः पार्याय च वार्याय च नमः पतर्नाय च तरनाय च नमः आश्रयाय च लाद्याय च नमः शिष्याय च प्रेम्याय च नमः स्कस्याय च प्रवाह्याय च इत्यष्टमोऽनुवाकः श्रीमद्गुरु पंच ओम नमः हिरण्याय च प्रपद्याय च नमः किगुंशिलाय च क्षणाय च नमः कपर्दने च पुलस्ते च नमो गोष्ठाय च गुह्याय च नमः स्थल्याय च गेयाय च नमः काष्ठाय च गवरिष्ठाय च नमो हृदयाय च निविष्टाय च नमः पापं सौर्याय च रस्याय च नमः शुष्याय च हृदयाय च नमो लोक्याय च लोक्याय च नमो ऊर्म्याय च कूर्म्याय च नमः पर्ण्याय च पर्णशब्दाय च नमः पगर्माय च भिन्नते च नमो आख्यदते च प्रख्यदते च नमो वकिरतेभ्यो देवानागुरुदेभ्यो नमो विष्णुतेभ्यो देवानागुरुदेभ्यो नमो विष्णुतेभ्यो देवानागुरुदेभ्यो नमो अनिरतेभ्यो देवानागुरुदेभ्यो नमो अनिरतेभ्यो देवानागुरुदेभ्यः इति नमो नमः श्रीमद्गुरु कोणी बोलायचं नाहीये पाठीमागे जयकार मारायचा आहे ओम रापे अंधसस्पते दरिद्रं निजलोलितां मेषां पुरुषाणां